वर्तते, वाग्देव्याः एव आराधनं वर्तते। अतः देव्याः स्मरणं वन्दनं च आवश्यकमिति। यः अस्माभिः यत्किमपि ज्ञातम् अधीतं वा तस्य झटिति पुनरावलोकनं कुर्मः। किं किं ज्ञातं ह्यः? वदतु भवान्। यः किं किं ज्ञातं? प्रथमे सत्रे किम् अभवत्? उद्घाटनसत्रे कः विषयः चर्चितः? भवान् वदतु। मया पृष्टं यत् प्रथमे सत्रे उद्घाटनसत्रे किं ज्ञातम् अस्माभिः? भवती वदतु। तत्र अस्मदीयः एकः काव्यशास्त्रज्ञः वर्तते, तस्य मतं महोदयेन अत्र उपस्थापितं। कः सः? रामकुमार शर्मणा महोदयेन तत्तु मतम् उपस्थापितं। कस्य? आनन्दवर्धन आचार्यस्य, आनन्दवर्धनस्य यः अभिप्रायः वर्तते, यः वा सिद्धान्तः वर्तते, सः अत्र स्थापितः महोदयेन, आचार्येण। अनन्तरं किं जातम्? द्वितीये सत्रे, भोजनोत्तरसत्रे किं कृतं युष्माभिः? तत्पूर्वं किमपि कृतं वा? किं कृतं? साक्षात् अनुवादः कृतः। कथम् आसीत् सः अनुभवः? सहजं सरलं कार्यं, किञ्चित् कठिनम्, अतीव कठिनं, कथं भासते? मध्यमम्। आरम्भः एव अनुवादेन कृतः अस्माभिः, न वा? साक्षात् कार्यशालायाः आरम्भः एव अनुवादेन कृतः अस्माभिः। यतोहि एषा कार्यशाला न केवलं नाम्ना कार्यशाला वर्तते, नाम्ना कार्यशाला न वर्तते, अत्र साक्षात् कर्म अपेक्षितं, कार्यं किमपि करणीयमस्ति, तस्य कार्यस्य स्वरूपं किमस्ति? अनुवादः इति, न वा? कार्यस्य स्वरूपमस्ति अनुवादः इति। परं कार्यसिद्ध्यर्थं कोऽपि पूर्वाभ्यासः आवश्यकः, पूर्वसिद्धता आवश्यकी कार्यसिद्ध्यर्थं। भवन्तः किं चिन्तयन्ति? अस्य कार्यस्य सिद्ध्यर्थं पूर्वसिद्धता का करणीया? चिन्तयन्तु। अत्र टू वे कम्युनिकेशन आवश्यकमस्ति। केवलम् अहं वदामि, अयं न उपदेशः खलु, एषा तु चर्चा वर्तते। तर्हि अनुवादकार्यस्य सिद्ध्यर्थम्, अनुवादकार्यस्य सम्पादनार्थं का पूर्वसिद्धता आवश्यकी? ज्ञानम् आवश्यकं, शब्दानां ज्ञानम् आवश्यकम्, अपि च कोऽपि एकः वदतु। शब्दचयनं कथं कर्तव्यम्? उपविशतु भवान्। भाषाज्ञानम् आवश्यकम्, संस्कृतपर्यायी शब्दानां ज्ञानं, परं तत् पूर्वं किमपि आवश्यकमस्ति? अनुवादः इति एकम् उपयोजनं वर्तते। भाषायाः अध्ययनं वयं किमर्थं कुर्मः? साक्षात् भाषाज्ञानार्थम्, अपि च तस्य उपयोजनार्थं। यथा मया संस्कृतं पठितं, संस्कृतेन अध्यापनार्थं संस्कृतस्य सम्यक् ज्ञानम् आवश्यकं, न वा? संस्कृतेन अध्यापनम् इति एकम् उपयोजनं वर्तते संस्कृताध्ययनस्य। अवगतं वा? संस्कृतेन अध्यापनम् इति एकम् उपयोजनं वर्तते। एवमेव कथं उपयोजनं भवेत्? कस्यापि भाषायाः ज्ञानस्य
के भिन्नः मार्गः उपयोजनस्य तया भाषया लेखनम् इति एकम् उपयोजनम् अवगतं वा यत्किमपि अहं पृच्छामि स पृच्छा अवगता वा संस्कृतेन सुभाषितम् एकं वर्तते न एकपक्षो विहग प्रयाति इति तस्य अन्तिमः चरणः कोऽपि जानाति तं सुभाषितं ज्ञानं प्रधानं न तु कर्महीनं कर्म प्रधानं न तु बुद्धिहीनं तस्मात् द्वयोरेव भवेत् सुसिद्धिः न एकपक्षो विहग प्रयाति ज्ञानं प्रधानं न तु कर्महीनम् अत्र ज्ञानमिति किम् शास्त्रज्ञानं शास्त्रज्ञानं तु आवश्यकं प्रधानमेव परं विना कर्म तन्न प्रधानम् अत्र कर्म इति किम् तस्य शास्त्रस्य साक्षात् उपयोजनं न वा कर्म प्रधानं न तु बुद्धिहीनं कार्यम् आवश्यकम् उपयोजनम् आवश्यकं परं बुद्धिं विना उपयोजनं कर्तुं न शक्यते न करणीयमेव अत्र बुद्धि इति किं शास्त्रज्ञानं सिद्धान्तानां सम्यक् अध्ययनम् एकपक्षः विहगः यथा न प्रयाति तथैव शास्त्रं शास्त्रस्य अध्ययनं तस्य उपयोजनं च इति द्वयमपि आवश्यकम् अत्रापि तत् प्राप्यते अस्मिन् सन्दर्भे अपि अस्याः कार्यशालायाः सन्दर्भे अपि एतद् उचितमेव तर्हि अनुवादः इति साक्षात् अनुवादः इति यदि कार्यं वर्तते तर्हि तस्य अपरः पक्षः कः तस्य अपरः पक्षः कः अनुवादः इति कार्यं कर्म तस्य अपरः पक्षः पूर्वसिद्धता का करणीया शास्त्रज्ञानम् आवश्यकं सिद्धान्तानां ज्ञानम् आवश्यकं न वा अवगतं वा सिद्धान्तानां ज्ञानम् आवश्यकम् एवं अस्याः कार्यशालायाः पक्षद्वयं वर्तते एकतः सिद्धान्तानां सम्यक् ज्ञानं सम्यक् अध्ययनम् अनुवादविषयकाः ये सिद्धान्ताः वर्तन्ते तेषां सम्यक् अध्ययनं तदनुसृत्य कार्यम् अनुवादः द्वितीये दिने अस्मिन् प्रथमे सत्रे अस्माभिः थियरी अर्थात् सिद्धान्तस्य अध्ययनं करणीयम् आरब्धव्यम् अस्तु तर्हि विषयः अवगतः किं भवेत् अस्मिन् सत्रे तत् ज्ञातम् अस्तु अस्मिन् विषये आनन्दवर्धनस्य सिद्धान्तः कथमस्ति तत् केवलं मम न सम्यक् अधीतं केवलं ज्ञातम् अस्माभिः यः अद्य केचन पाश्चात्याः विद्वांसः सन्ति तैः किं किम् उक्तमस्ति अनुवादविषये तस्यापि ज्ञानम् आवश्यकम् यद्यपि पाश्चात्यं तद् न निषिद्धम् अस्माकं कृते न वा अनुमतम् अनुवादस्य भिन्नः आयामाः सन्ति आयामाः एकः अस्ति शब्दान्तरम् अपरः भाषान्तरम् इतोपि एकः
रूपान्तरम्। शब्दान्तरं, भाषान्तरं, रूपान्तरम् इति। एतः संज्ञः स्वयं स्पष्टः खलु। ज्ञातुमिच्छामि प्रथमं तावत् भवद्भिः किम् अवगतम्? शब्दान्तरम् इति किं, भाषान्तरम् इति किं, रूपान्तरम् इति किं? शब्दान्तरम् किं सूच्यते अनेन? हाँ, यदा कश्चित् शब्दः अस्ति, तस्य शब्दस्य यः अर्थः अस्ति, एकेन एव वाक्येन तस्य अन्यः अर्थः अपि आगच्छति। यथा मित्रः मित्रम्, उभयोः शब्दयोः मध्ये भिन्नार्थः प्रतीयते, तत्तु अर्थान्तरम्। हाँ, यथा शब्दः वर्तते रामः, तथैव दाशरथी। सत्यम्। यथा शिवः स्मररिपुः। अन्येषां भिन्नानां वा शब्दानां प्रयोगः इति शब्दान्तरम्। यथा भाषा तु समाना एव। संस्कृतात् संस्कृते एव किमपि पद्यं वर्तते, तस्य गद्य अनुवादः क्रियते, एतदस्ति शब्दान्तरम्। तर्हि किं भवेत् भाषान्तरम् इति? अन्या भाषा इति भाषान्तरम्। यथा भाषाद्वयम् अत्र आवश्यकम्। यथा संस्कृतात् आङ्ग्लभाषायां, शाकुन्तलं कालिदासेन रचितं केनापि पाश्चात्येन कविना, तस्य आङ्ग्लभाषाया अनुवादः कृतः। कोऽपि जानाति कः सः? विलियम जोन्स अनेन आङ्ग्लभाषया अनुवादः कृतः। एतदस्ति भाषान्तरम्। इतोपि एकमस्ति रूपान्तरम् इति। किं भवेत् तत्? पश्यतु, भाषा इति एकं रूपमस्ति, स्वरूपमस्ति। कस्य रूपमस्ति? अस्माकं मनसि यः अभिप्रायः विद्यते तस्य मूर्तं रूपमस्ति अस्माभिः चितः शब्दः। अधुना कथयतु, रूपान्तरे किं भवितुमर्हति? अर्थः तु स एव, अर्थः तु स एव, रूपम् अन्यत्। हाँ, रूपान्तरं नाम यथा कालिदासेन विरचितम् अभिज्ञानशाकुन्तलं, तत्र सरलीकृत्य तेन लिखितं, तैः महोदयैः लिखितं। तद्वदेव बाणभट्टेन लिखितं यथा कादम्बरी, तत्र या भाषा बहु कठिना क्लिष्टा, अतः उभयोः भाषयोः मध्ये किञ्चित् भिन्नता दृश्यते। तत्तु शब्दान्तरमेव न वा? रूपान्तरं नाम भाषा इति अभिव्यक्तेः माध्यमम् एकमस्ति। उपविशतु। अभिव्यक्तेः, अभिप्रायस्य व्यक्तीकरणार्थं चितं माध्यमम् अस्ति भाषा इति। इतोपि अन्यं माध्यमं चयितुं शक्यते वा? मम मनसि ये विचाराः सन्ति तेषां प्रकटीकरणार्थम् अन्यं किमपि माध्यमं भवितुम् अर्हति वा? सत्यं सत्यं। बॉडी लैंग्वेज इति एका संज्ञा वर्तते आङ्ग्लभाषायां। बॉडी लैंग्वेज, देह भाषा।
किमिदं बॉडी लैंग्वेज इति? देहस्य अपि भाषा वर्तते वा कापि? वर्तते वा? सत्यं वर्तते। परं भाषते इति भाषा इति तु अस्माभिः पठितं। तर्हि देहः अपि वक्तुं शक्नोति वा? अभिव्यक्ति शक्या आंगिकाभिनयेन। सत्यं? तर्हि रूपान्तरम् इति, रूपान्तरम् इत्यत्र किम् अपेक्षितं? भाषां विहाय यत् किमपि अन्य माध्यमं वा भवितुम् अर्हति, तेन माध्यमेन अभिव्यक्ति इति रूपान्तरम्। यथा शाकुन्तलम्, शाकुन्तले शकुन्तलायाः वर्णनं प्रथमे अंके वा तृतीये अंके वा कालिदासेन कृतमस्ति। कोऽपि श्लोकः? सरसिजमनुविद्धं शैवलेनापि रम्यम्। तं श्लोकम् अनुसृत्य राज्ञा रविवर्मणा चित्रमेकम् आलेखितम्। एतत् किमस्ति? रूपान्तरम्। एवम् अनुवादस्य एते आयामाः सन्ति: शब्दान्तरं, भाषान्तरं, रूपान्तरम्। अभी एतत् स्पष्टं? कापि पृच्छा? अग्रे गच्छामः। अस्माकं फोकस् तु अस्यां कार्यशालायां भाषान्तरे एव भव्यः। क्लियर करोमि? भाषान्तरं किं किम् आवश्यकम्? भाषान्तरस्य कृते किं किम् आवश्यकम्? हेतुः कः? काव्यप्रकाशे कारिका वर्तते। का सा कारिका? तामेव अनुसरामः अत्र। शक्तिः, निपुणता, अभ्यास। शक्तिः इति किम्? प्रतिभाशक्तिः न वा? भाषान्तरार्थम् अनुवादार्थं वा अपि एषा आवश्यकी। भवन्तः किं चिन्तयन्ति? प्रतिभा आवश्यकी ननु? परं प्रतिभा तु नूतन निर्माणार्थम् आवश्यकी। अत्र किमपि नूतनं निर्मीयते वा? न। पश्यामः भाषायाः साक्षात् स्वरूपं कथं वर्तते। भाषा मध्ये मध्ये आङ्ग्लसंज्ञानां प्रयोगमपि करोमि। तत्र वर्तते फॉर्म, वर्तते कंटेंट। कंटेंट इति किम्? आशयः, अर्थः। मनसि यः आशयः वर्तते सः कंटेंट। तस्य अभिव्यक्ति
यथा भवति सः एव फॉर्म। एतत्तु कालिदासेन अपि उक्तमस्ति रघुवंशस्य प्रथमे श्लोके एव। कः सः श्लोकः? वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती। तु साक्षात् भाषायाः स्वरूपम् अस्ति, अयं सिद्धान्तः अस्ति भाषाशास्त्रे। यदा वयम् अनुवादं कुर्मः तदा स एव आशयः भाषान्तरेण स्पष्टीकरणीयः। अत्र प्रतिभा आवश्यकी उत न। तत्वज्ञानस्य परिभाषा यदि उपयोजनीया तर्हि शब्दः इति शरीरम्, अर्थः इति एवमेव वदति आनन्दवर्धनः। अधुना शरीरान्तरं करणीयमस्ति, अन्यत् शरीरं धारणीयमस्ति। यथा आत्मा जीर्णं शरीरं त्यक्त्वा नूतनं शरीरं प्रविशति, सा एव प्रक्रिया अनुवादे अपि भवितुम् अर्हति। तर्हि तत्र निर्मिति भवति उत न? भवन्तः किं चिन्तयन्ति? नूतना निर्मिति सा न वा? नूतनं शरीरं धारणीयं न वा? पुनर्जन्म इव आत्मनः अर्थस्य आशयस्य पुनर्जन्म इव। अतः एषा तु नूतना निर्मिति एव। तदर्थं प्रतिभाशक्ति आवश्यकी। प्रतिभां विना विना प्रतिभाम् अनुवादः न शक्यः। अनुमतः? अग्रे गच्छामः। अभ्यासः इति किम्? तत्र काव्यशास्त्रे अभ्यासेन किं सूच्यते? काव्यज्ञशिक्षया अभ्यासः। अभ्यासः इति किम्? विस्मृतं वा? पुनः पुनः करणीयम्। यः भोजनोत्तरे सत्रे अनुवादः कृतः, सायंकाले पुनः अन्यत् पृष्ठं स्वीकृतम् अनुवादः कृतः, एवमेव प्रतिदिनं पुनः पुनः करणीयम् इति अभ्यासः। निपुणता कथं प्राप्यते? लोक शास्त्र काव्य आदि आवेश। अत्र कस्य शास्त्रस्य सम्यक् ज्ञानम् आवश्यकम्? व्याकरणस्य। केवलं व्याकरणस्य? व्याकरण कला चतुर्वर्ग गजदुरग खंगादि। अयं तु नाम आजन्मं केवलम् अध्ययनमेव करणीयम्। आजन्म पश्यामः तावदेव सारांशेण एतत् एतत् सर्वम्। अत्र कापि पृच्छा वर्तते? अग्रे गच्छामः। भाषाद्वयस्य
सम्यक् ज्ञानम् आवश्यकं भाषान्तरणार्थम् इति तु एषा तु भूमिः वर्तते। भाषाद्वयस्य सम्यक् ज्ञानम् आवश्यकम्। अधुना सम्यक् ज्ञानं कथं प्राप्तुं शक्यते? भाषायाः अध्ययनस्य कस्यापि भाषायाः अध्ययनस्य प्रायः त्रयः स्तरः वर्तन्ते। केचन भाषाविदः वदन्ति यद् भाषा इति एकं मिष्टान्नमस्ति, पेस्ट्री इति। आस्वादितं वा? पेस्ट्री इति एकं मिष्टान्नमस्ति, भाषा पेस्ट्री सदृशी अस्ति। एवं दृश्यते ननु पेस्ट्री? अत्र अत्र किमस्ति? क्रीम वर्तते, क्रीम क्रीम। तथैव भाषायाः क्रीम किमस्ति? यदा वयं कस्यापि भाषायाः अध्ययनं कुर्मः, शृणुमः वा? भाषायाः संज्ञानं कथं भवति? श्रवणेन। किं शृण्मः वयं? न वाक्यानि, सत्यं। साक्षात् आचार्य एव तत् उपस्थितः। परं छात्रैः अत्र रिस्पान्स् दातव्यः, प्रत्युत्तराणि छात्रैः एव यत्नः करणीयः। तर्हि भाषायाः प्रथमः स्तरः संज्ञानं कथं भवति? प्रथममेव ध्वनिमाध्यमे। एतेषां ध्वनीनां कापि विशिष्टा व्यवस्था वर्तते, न वा? के सर्वे ध्वनयः संस्कृतेन? संस्कृतभाषायां ध्वनयः के सन्ति? वदन्तु। अरे, संस्कृतभाषायां ध्वनयः के सन्ति? स्वराः, व्यञ्जनानि, एते सर्वे ध्वनयः। अ आ इ ई उ ऊ। व्याकरणे तस्य क्रमः परिवर्तितः। ऐ उन् ऋल् ऋक् ए ओं ऐ औच्। परं क ख ग घ ङ च छ ज ञ ट ठ ड ण ण इति मातृकापाठः। किमर्थम् अयं क्रमः मातृकापाठे अपि? क ख ग घ ङ च छ ज एकः विशिष्टः क्रमः दृश्यते। किमर्थम् एषः क्रमः? ध्वनीनां कानिचन उच्चारण वैशिष्ट्यानि सन्ति। यथा क ख ग घ ङ एते सर्वे, प प ब भ म एते सर्वे, एषा एव व्यवस्था अस्ति। उच्चारण वैशिष्ट्यानि अनुसृत्य ध्वनीनां एका विशिष्टा व्यवस्था वर्तते, नैसर्गिकी। सः भाषाध्ययनस्य प्रथमस्तरः। भाषायाः सम्यक् ज्ञानार्थं ध्वनि व्यवस्थायाः ज्ञानम् आवश्यकम्। अन्यत् किमस्ति? केवलं ध्वनयः वर्तन्ते भाषायाम्, उत अग्रे गत्वा तेषां किमपि भवति? तेषां संकेतः वर्तते। कथम्? उदाहरणं ददातु। सत्यं। तर्हि अत्र ध्वनयः के? जलम् इत्यत्र एकत्र
जल इति शब्द निर्माणं भवति। एषः अग्रिमस्तरः भाषायाः। संरचना अस्याः संरचनायाः आयामद्वयं वर्तते। अयमेकः आयामः शब्दाः नैके शब्दाः एकत्र किं निर्मान्ति? अयम् अपरः आयामः। भाषायाः सम्यक् ज्ञानार्थं तत्र शब्दनिर्मितिः कथं भवति तस्य ज्ञानम् आवश्यकं। केन शब्देन कः अर्थः सूच्यते तस्य सम्यक् ज्ञानम् आवश्यकं। शब्दानां परस्परसम्बन्धः कथं वर्तते, यथा समानार्थकाः शब्दाः वर्तन्ते, विरुद्धार्थकाः शब्दाः वर्तन्ते, अस्य परस्परसम्बन्धस्य सम्यक् ज्ञानम् आवश्यकं। शब्दैः वाक्यस्य निर्मितिः कथं भवति तस्य ज्ञानम् आवश्यकम्। यथा संस्कृतेन भारतीय भाषासु वा वाक्य निर्मिति कथं भवति, कः क्रमः दृश्यते। शब्दैः वाक्यं कथं निर्मीयते, यतोहि भवतां नामधेयं किम्? ओंकार इति एकः शब्दः, पठति इति अपरः, संस्कृतम् इतोपि अन्यः। वाक्य निर्माणं कुरुतः। ओंकारः संस्कृतं पठति, अत्र ओंकार इत्यस्य ओंकारः इति पदनिर्माणं कृतम्। अनन्तरं कर्ता। आङ्ग्लभाषायां किं भवति? ओंकार ओंकार पठति स्टडी लर्न संस्कृत संस्कृत। आङ्ग्लभाषायां वाक्य निर्माणं कथं भवति? कथयतु, वाक्यं कथयतु। ओंकार स्टडीज संस्कृत। कोऽपि भेदः वर्तते वा? दृश्यते वा कोऽपि भेदः संस्कृते आङ्ग्लभाषायां च? क्रिया मध्ये अस्ति, परं भारतीय भाषासु क्रियापदम् अन्तिमे स्थाने वर्तते। एषा अस्ति वाक्य संरचना। अवगतम्? इतोपि भाषायाः अध्ययनस्य आयामः भवितुम् अर्हति। कः सः? तत्तु संरचनायाः एव। सत्यम्। अर्थः। भाषायाः शरीरं नाम ध्वनि, तैः निर्मिताः शब्दाः, शब्दैः निर्मितानि वाक्यानि। भाषायाः आत्मा इति आशयः, अभिप्रायः, अर्थः। अयम् अव्यक्तः, शब्दाः वाक्यानि च व्यक्तानि। अनुवादस्य प्रक्रियायां भाषाद्वयस्य सम्यक् ज्ञानम् आवश्यकम्। सम्यक् ज्ञानम् इति ध्वनिव्यवस्थायाः ज्ञानं, संरचना ज्ञानम्, अर्थस्य ज्ञानम्।
अर्थे अपि तत्र नैके आयामः सन्ति। अस्माभिः साहित्यं काव्यशास्त्रं पठितमस्ति। तर्हि वाच्यार्थः, लक्ष्यार्थः, व्यङ्ग्यार्थः इति सर्वं। यदा वयम् अनुवादं कुर्मः तदा एका वर्तते SL इति संक्षेपः, आङ्ग्लभाषायां संज्ञा वर्तते सोर्स लैंग्वेज इति। संस्कृतेन किं वक्तुं शक्यते? अनुवादः एव, साक्षात् अनुवादं कुर्मः। मूलभाषा वा स्रोतभाषा? यतोहि अन्या भाषा अपि मूलभाषा एव। स्रोतभाषायाः, स्रोतभाषातः TL इत्यत्र अनुवादः भवति। टार्गेट लैंग्वेज इत्यस्य संस्कृतेन अनुवादः कथं करणीयः? संज्ञा अस्ति एषः। केचन वदन्ति लक्ष्य, अन्ये केचन लक्षित भाषा। सम्यक्, संज्ञाद्वयमपि सन्ति। सोर्स लैंग्वेज तः टार्गेट लैंग्वेज मध्ये, स्रोत भाषातः लक्ष्य भाषायां, लक्षित भाषायां भाषान्तरं करणीयम्। तत्र स्रोत भाषायाः ध्वनि व्यवस्था ज्ञातव्या, संरचना ज्ञातव्या, अर्थ व्यवस्था वर्तते तस्य। अपि च टार्गेट लैंग्वेज लक्षित भाषायाः अपि ध्वनि व्यवस्था, संरचना, अर्थव्यवस्था एतेषां सम्यक् ज्ञानम् आवश्यकम्। कानिचन उदाहरणानि पश्यामः। कियत् समयः अवशिष्टः? 15 मिनिट्। भवद्भिः एव चयनीयं करणीयं, श्रुतभाषायाः, लक्षितभाषायाः च। श्रुतभाषा का भाव्या? संस्कृतं वा, आङ्ग्लभाषा वा, मराठी भाषा वा, हिंदी भाषा वा? हिंदी। हिंदी, मराठी, कापि प्रादेशिक भाषा। अत्र भिन्नेभ्यः प्रान्तेभ्यः छात्राः सन्ति। अस्तु, प्रथमस्तरः ध्वनि व्यवस्था। ध्वनि व्यवस्थायां कोऽपि भेदः वर्तते वा? संस्कृते प्रादेशिक भाषासु यथा मराठी, हिंदी, गुजराती भेदः वर्तते। ध्वनयः ते एव सर्वे न वा? प्रायः इति न वक्तव्यं, ते एव सर्वे ध्वनयः, उत केचन अधिकाः सन्ति प्रादेशिक भाषासु न वा सन्ति। संस्कृत भाषायां कोऽपि ध्वनि वर्तते, परं मम प्रादेशिक भाषायां तु स नास्ति। रि, लृ, लकार, क्लुप्ति इत्यत्र यः वर्तते सः। सत्यं? वदतु, स्वैरं वदतु। र उदाहरणं तावत् ददातु। अजमध्यस्य णकारस्य सः णकारः ळ, मराठी भाषायां ळ वर्तते। बाळ इति
वदन्ति सर्वे बाल गंगाधर तिलक इति, परं संस्कृतेन तु बालः तिलकः ळ मराठी भाषायां वर्तते। अन्यापि भाषा वर्तते वा कापि यत्र ळ भवति? उत्कल भाषायां, हिमाचल, परं संस्कृतेन तु न वर्तते। एतत् अस्ति उदाहरणं ध्वनेः। व्यवस्थायां कोऽपि भेदः दृश्यते वा? ध्वनि व्यवस्थायां कोऽपि भेदः दृश्यते वा? ध्वनि व्यवस्था इत्यत्र कः अभिप्रायः अस्ति? संधि व्यवस्था। आंग्लभाषायां फोनोलॉजी इति उच्यते। संधि व्यवस्थायां कोऽपि भेदः दृश्यते वा? केचन संधि नियमः संस्कृतेन अपरिहार्याः, परं मराठी भाषायां, हिमाचली भाषायां, गुजराती भाषायां वा ते तथा न सन्ति। यथा छेच इति सूत्रमेकं वर्तते। छेच स्पष्टीकरोतु। यदा सच्छिद्र स अत्र अन्ते अ आयाति, ह्रस्वस्वरः, अनन्तरं छ, अतः मध्ये च, सच्छिद्र। और मराठी भाषायां सच्छिद्र इति अपि लेखितुं शक्यते। एते सन्ति विशिष्ट नियमः, भाषा विशिष्ट नियमः। अभी एतेषां नियमानां ज्ञानम् आवश्यकम् अनुवादार्थं। किं चिन्तयन्ति भवन्तः? आवश्यकं किमर्थम्? यतोहि अनुवादः न केवलं मौखिकः, लेखनीयः। तर्हि मूलभाषायाः, स्रोतभाषायाः ध्वनिव्यवस्था का वर्तते, अपि च लक्ष्यभाषायाः ध्वनिव्यवस्था का वर्तते, तत्र भिन्नत्वं किमस्ति, तस्य सम्यक् ज्ञानं विना यत्किमपि अनुदीतं पाठ्यं वर्तते तस्य लेखनं सम्यक् न भवेत्, अनुमतम्। अतः एव ध्वनिव्यवस्थायाः सम्यक् ज्ञानम् आवश्यकम्। अग्रे शब्दसम्पत्। प्रायः यथा अनेन उक्तं, सर्वासु एव भारतीय भाषासु ते एव शब्दाः। कोऽपि भेदः वर्तते वा? यदि आंग्ल भाषा सोर्स लैंग्वेज वर्तते, स्रोत भाषा, मराठी भाषा टार्गेट लैंग्वेज वर्तते, लक्षित भाषा, तर्हि बहु कष्टः। यथा आंग्ल भाषायां काउ इति पदमेकम् अस्ति। काउ अस्य कः अर्थः आंग्ल भाषायां? गोविंद। पर मराठी भाषायां तु काउ इति काकः। तर्हि बहु कष्टः। भारतीय भाषासु सर्वं समानं, शब्द निर्माणं, वाक्य निर्माणं तथैव भवति उत भेदः? कस्यापि भाषायाः कानिचन वैशिष्ट्यानि सन्ति संरचनायाः। संस्कृतस्य वैशिष्ट्यमेकं कथयतु। वाक्यरचनायाः वैशिष्ट्यमेकं। कर्ता कर्म क्रियापद इति तु सामान्यः नियमः, परं वैशिष्ट्यानि वर्तन्ते। तत्तु भारतीय भाषासु भवति एव शब्दनिर्माणे। तत्रापि एषा चर्चा शब्दनिर्माणविषये वर्तते, विभक्तियोगः इति। विभक्तियोगे अपि संस्कृत भाषायां यद् भवति तदेव हिंदी भाषायां भवति इति न। उदाहरणमेकं ददातु। संस्कृतेन तद् भवतु, वयं
विभक्ति योग विषये चर्चां कुर्मः। रामस्य इत्येतदर्थम् एकमेव रामका इत्यत्र शब्दद्वयम् अपेक्षितम्। कथं? हिन्द्यां यदि वच्मि चेत् राम का लेखन विषय। परं भवन्तः जानन्ति वा शब्द निर्माणे अपि हिंदी भाषायां संस्कृत भाषायां च केचन भेदाः सन्ति। तत्र अहं वाक्यमेकं स्मरामि। अहं मूलतः मुम्बैतः अस्मि। तर्हि मुम्बय्यां प्रतिदिनं रेलयानेन गमनम् आवश्यकं। तर्हि उद्घोषणाः भवन्ति। तर्हि एका उद्घोषणा मया श्रुता, प्लेटफॉर्म क्रमांक 2 पर आने वाली आगामी लोकल दादर जाने वाली धीमी लोकल है। दादर ज्ञातं सर्वे? अत्र कोऽपि दोषः वर्तते वा? संस्कृतज्ञः कथयितुं शक्नुमः। केनापि उक्तं। किमर्थं भोः? किमर्थं दादर को इति? को इति द्वितीया विभक्ति है गमनार्थ। परं मम निरीक्षणम् एवमस्ति यत् साम्प्रतं हिंदी भाषायां सर्वासां विभक्ति प्रत्ययानां प्रयोगः न भवति। विशेषतः गत्यर्थे द्वितीया विभक्ते प्रत्ययस्य लोपः एव। प्लेटफॉर्म क्रमांक 2 पर आने वाली आगामी लोकल दादर जाने वाली धीमी लोकल है। न वा? अत्र दादर इत्यत्र द्वितीया विभक्तेः प्रत्ययस्य प्रयोगः आवश्यकः। लोपः एव। भाषाविदः आधुनिकाः भाषाशास्त्रज्ञाः मन्यन्ते यत् एषा एव प्रकृतिजाता अस्ति प्रान्तीय भाषा। हिंदी भाषायां यदि अनुवादः करणीयः तर्हि शब्द निर्माण विषये तस्याः भाषायाः प्रकृति का अस्ति तस्य सम्यक् ज्ञानम् आवश्यकं। न वा? अनुमतम्। एवमेव अस्ति वाक्यरचना विषये। यदि हिंदी भाषातः संस्कृतेन अनुवादः करणीयः तर्हि संस्कृते वाक्यरचनायाः कानिचन वैशिष्ट्यानि सन्ति। यथा सति सप्तमेः प्रयोगः। न वा? सति सप्तमी एका वैशिष्ट्यमेकमस्ति। तर्हि संस्कृतेन यदि अनुवादः करणीयः तर्हि एतादृशानां वैशिष्ट्यानां सम्यक् ज्ञानम् आवश्यकं। तेन अनुवादः सम्यक् भवितुम् अर्हति। अवगतम्? अग्रे गच्छामः। अर्थस्य ज्ञानम् आवश्यकम्। अर्थविषये अपि सर्वाः भारतीयभाषाः समानाः एव उत भेदाः वर्तन्ते? कस्यापि शब्दस्य संस्कृतभाषायां विशिष्टः अर्थः परं तस्यैव शब्दस्य मराठी भाषायां गुजराती भाषायां वा अपरः एव अर्थः एवं दृश्यते वा? उदाहरणं चिन्तयन्तु चिन्तयन्तु। हाँ, संस्कृते तस्य प्रयोगः उत्सुककर्मणि भवति। हिन्द्यां अद्य रात्रौ मया वीरो त्वदर्थे साहसं कृतम् इति शर्विलकः वदति पृच्छकटिके। चौर्यकर्म कृतं तेन, तर्हि सः वदति साहसं कृतं। परं हिंदी भाषायां हिन्द्यां तथा नास्ति। तत्र शर्विलकेन यत् कृतं तत्तु कुत्सितकर्म एव, चौर्यकर्म। परं हिंदी भाषायां उन्होंने बहुत बड़ा साहस दिखाया और शत्रु को मार गिराया। उचितम्। इतोपि उदाहरणं मराठी भाषायां अपरोक्ष इति शब्दः एकः वर्तते। अर्थः कः? किम् अभिप्रेतम्? अपरोक्ष इत्यनेन प्रत्यक्ष। परम् अयं शब्दः मराठी भाषायां परोक्ष इति अर्थेन प्रयुज्यते। कथं? किमर्थं? सा एव रूढी जाता अस्ति। एवं अर्थान्तरणं
कालम् अनुसृत्य भवत्येव। तस्यां भाषायामपि यथा मृगः इति शब्दः, कः अर्थः मृगः इति शब्दस्य? हरिणः, केवलं हरिणः इति एव, कोऽपि वन्यः पशुः। तर्हि प्रारम्भे तु मृगः इति शब्देन वन्यः पशुः इति अर्थः सूचितः। अनन्तरम् अर्थस्य संकोचः जातः, यतो हि मृगया कस्य क्रियते, प्रायः मृगाणां। किं मृग्यते, सिंहः वा जम्बुकः वा, मृगः एव। अतः अर्थस्य संकोचः जातः। एवं अर्थान्तरणं भवति कालम् अनुसृत्य। अत्र तु भाषाद्वयं द्रष्टव्यं खलु। तर्हि कालम् अनुसृत्य किं किं परिवर्तनं जातं तस्य संज्ञानम् आवश्यकम्। मूलभाषायां श्रुतभाषायां किं परिवर्तनं ज्ञानं तस्य तु ज्ञानम् आवश्यकमेव। अपि तु लक्षितभाषायां किं परिवर्तनं जातमस्ति तस्यापि ज्ञानम् आवश्यकं। तर्हि एषः किञ्चित् न सुगमः प्रान्तः एषः अर्थस्य ज्ञानम्। केनापि उक्तम् आरम्भे कस्य कस्य ज्ञानम् आवश्यकम् इति मया पृष्टं, तदा केनापि उक्तं व्याकरणज्ञानम् आवश्यकम्। तदा मया पृष्टम् आसीत् केवलं व्याकरणस्य ज्ञानं पर्याप्तं वा? अधुना ज्ञातुम् इच्छामि भवतां सर्वेषाम् अभिप्रायः। व्याकरणम् इति यदा वयं वदामः प्रायः साम्प्रतं वाक्यरचना वाक्यसंरचनायाः अध्ययनम् इति अपेक्षितं। केवलं तदेव पर्याप्तं वा? न खलु। एते ये स्तरः वर्तन्ते, भाषा एका पेस्ट्री रूपिणी, पेस्ट्री इव वर्तते सा। तस्य ये स्तरः वर्तते तेषां सर्वेषां स्तराणां सम्यक् ज्ञानम् आवश्यकम्। प्रत्येकं स्तरस्य एकैकम् उदाहरणम् अस्माभिः दृष्टम्। अहं चिन्तयामि यत् उदाहरणम् एकम् अपि पर्याप्तमस्ति रियलाइजेशन कृते, संज्ञानस्य कृते। यत् अनुवादः इति न सामान्यः विषयः, न सामान्यं कर्म यथा यः अस्माभिः कृतं, तस्य पूर्वसिद्धता आवश्यकी। एषा अस्ति सा पूर्वसिद्धता। एवम् उक्त्वा सिद्धान्तपक्षस्य एतत् प्रथमं सत्रम्। अत्र एव मम पक्षतः सम्पन्नं। यदि कापि पृच्छा वर्तते अस्मिन् विषये तर्हि प्रष्टव्यम्। भवती उदाहरणमेकं। तत्र सौन्दर्यम् अपेक्षितं दारुण इत्यत्र, परं संस्कृतेन तथा नास्ति। अन्या अस्ति भीषण, भीषण सुन्दर, भीषण सुन्दर इति प्रयोगः क्रियते बाङ्ग्लाभाषायां। संस्कृतेन कर्तुं शक्यते वा? भीषणं सुन्दरं च एकत्र भवितुम्। चायं खादामि इति। तर्हि अपि भवन्तः चिन्तयति संस्कृतेन यदि बाङ्ग्लाभाषायाम् अनुवादः करणीयः तर्हि अस्य ज्ञानम् आवश्यकमस्ति। अनेन ज्ञानेन विना अनुवादः सम्यक् भवितुं न अर्हति। अयमेव सारांशः अस्य सत्रस्य। अस्तु, तर्हि युष्माभिः सर्वैः यत्किमपि मया उक्तं तत् सर्वं श्रुतम् अधीतं च इति चिन्तयामि। धन्योऽस्मि। धन्यवादः। अधुना अपेक्षा अस्ति वा बहिर्गन्तुम्?